Hari Om Namaste. Let us chant Srimad Bhagavad Gita, 3rd chapter, Karma Yoga, shlokas 23 and 24. Yadi hyaham na varteyam jatu karmanya tandritaha mama vartmanu vartante manushyaah partha sarvashaha utseede yurime lokaha nakuryam karma chedaham sankarasya cha kartasyam upahanyamimah prajaah यदि ह्यहं न वर्तेयं यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं न कुर्यां कर्म चेदहं सङ्करस्य च कर्तास्याम् उपहन्यामि माः प्रजाः उपहन्यामि माः प्रजाः। हरिः ओम्।